येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्तस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवते शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठित शास्त्रकृत्यमे तावत् शिष्टः परिकरबन्धः क्रियते स ग्रन्थकारेण। एतावत्पर्यन्तम् अस्माभिः उदात्तविषये सूत्रम् अधीतं वर्तते, अनुदात्तविषयकं च सूत्रम् अधीतं वर्तते। इदानीं स्वरितविषयकं सूत्रमिदं वर्तते, समाहारः स्वरितः इति। प्रथमाध्यायस्य द्वितीयपादस्य 31तमं सूत्रमिदं, यत्र समाहारविषये सूत्रकारः स्वरितविषये सूत्रकारः सूत्रं व्याचष्टे। पदच्छेदः कथं भवति? समाहारः प्रथमाविभक्तौ एकवचनं, स्वरितः इति प्रथमाविभक्तौ एकवचनं। किं किम् अनुवर्तते इति चेत् तत्र अच् इति पदम् अनुवर्तते, उदात्तः इति अनुवर्तते, अनुदात्तः इति अनुवर्तते। उदात्तः अच् अनुदात्तः इति सर्वमत्र अनुवर्तते। इदानीं समाहारस्वरितः अस्य सूत्रस्य वृत्तिं पश्यामः। का वृत्तिः? उदात्त अनुदात्त स्वरसमाहारः यः अच् सः स्वरितसंज्ञो भवति। समाहारः अच् स्वरितः, तत्र समाहारः कस्य इति चेत् उदात्त अनुदात्त स्वराणां समाहारः इति। तत्र यः अच् भवति, यत्र उदात्तस्वरः एवं अनुदात्तस्वरः समाहृतो भवति, सः अच् स्वरितसंज्ञको भवति इति सूत्रार्थः आदौ गम्यते। परन्तु उदात्तः इति व्यवहारः, उदात्त इति शब्दस्य व्यवहारः लोके कुत्र क्रियते इति चेत् वर्णधर्मे क्रियते, एवं वा? उदात्तः इति अयं वर्णस्य धर्मः अथवा वर्णस्य गुणः इति, उदात्तगुणः इति। परन्तु अस्मिन् शास्त्रे उदात्तः इति संज्ञा कस्य कृता वर्तते इति चेत् उच्चैरुदात्तः इत्यत्र धर्मिणः इयं संज्ञा, एवं वा? उदात्तः यः अच्, उदात्तगुणयुक्तः यः अच्, स एव उदात्तः इति व्यवह्रियते, एवं वा? अस्मिन् शास्त्रे तथा एव व्यवहारः। अनुदात्तः इति कस्य नाम इति चेत् अचो नाम। अचः अनुदात्तः इति संज्ञा अस्मिन् शास्त्रे कृता वर्तते। ऊकालोज्झ्रस्वदीर्घप्लुतः इति सूत्रात् अच् इति पदम् अनुवर्तते। नीचैरनुदात्तः अस्य सूत्रस्य कः अर्थः? नीचैः उच्यमाने ताल्वादिसभागेषु स्थानेषु नीचैः निष्पद्यमानः यः अच्, सः अचेव अनुदात्तसंज्ञको भवति इति गुणस्य गुणिनि व्यवहारः एवं कृतः वर्तते। तद् यदि अत्र पश्यामः, समाहारस्वरितः इत्यत्र उदात्तशब्दस्य अनुवृत्तिर्वर्तते, उदात्त इति पदस्य अनुवृत्तिर्वर्तते, एवं अनुदात्तः इति पदस्यापि अनुवृत्तिर्वर्तते। इदानीम् अनुदात्त उदात्त शब्दाभ्यां कस्य ग्रहणं कर्तव्यम् इति चेत् अचः एव ग्रहणं कर्तव्यम्, एवं वा? संज्ञासूत्रात् अन्यत्र यत्र यत्र संज्ञायाः व्यवहारः भवति तत्र संज्ञिनः उपस्थितिर्भवति इति क्रमः। आकार ऐकार औकाराणां वृद्धिः इति संज्ञा विहिता वर्तते संज्ञासूत्रे। इदानीं यत्र यत्र वृद्धिरेचि अथवा सिचिवृद्धिः परस्मैपदेषु इत्यादिषु सूत्रेषु यत्र यत्र वयं वृद्धिः इति पदं पश्यामः, तत्र कस्य उपस्थानं भवति? आकार ऐकार औकाराणाम् उपस्थितिर्भवति, एवं वा? यत्र यत्र संज्ञाकरणं भवति, विधिप्रदेशेषु संज्ञिनः उपस्थितिर्भवति, एवं क्रमः वर्तते। इदानीम् अत्र सूत्रे
इदं सूत्रं संज्ञासूत्रम् अस्ति, परन्तु स्वरितसंज्ञाविधायकं सूत्रम्। अनुवृत्तिः कस्य इति चेत् उदात्त अनुदात्त इति शब्दस्य अनुवृत्तिर्वर्तते। उदात्त अनुदात्त शब्दयोरनुवृत्तिरत्र वर्तते। अत्र अनुवर्तमानम् उदात्त इति पदम् अथवा अत्र अनुवर्तमानम् अनुदात्त इति पदं कस्य उपस्थापकं भवति? संज्ञिनः उपस्थापकं भवति, एवं वा? उदात्तः इति अनुवर्तमानं पदम् अत्र उदात्तगुणयुक्तम् अचम् उपस्थापयति, एवम् अनुदात्तः इति पदम् अनुदात्तगुणयुक्तम् अचम् उपस्थापयति, एवं वा? यतोहि अत्र उदात्त अनुदात्त शब्दाभ्याम् अच् गृह्येते। परन्तु यदि वयम् एवं पश्यामः तदा कुत्र दोषः भवति इति चेत् समाहारस्वरितः इति उच्यते। समाहरणं तावत् गुणोर्भवति न तु अचः। अचोः समाहारः नास्ति। उदात्तगुणयुक्तस्य अचः अनुदात्तगुणयुक्तस्य अचः समाहरणं कुत्रापि न दृश्यते। किं दृश्यते तर्हि इति चेत् उदात्तगुणस्य अनुदात्तगुणेन सह अनयोर्मध्ये परस्परं समाहारः भवति। एवं स्थितिः वर्तते। अतः उदात्त अनुदात्त स्वरसमाहारः यः अच् स स्वरितसंज्ञो भवति इति सूत्रार्थः तावत् अपरिष्कृतः एव। परिष्कृतः सूत्रार्थः अयं न। अतः आदौ अनुवृत्तिसहितं सूत्रार्थं वर्णयति। उदात्त अनुदात्त स्वरसमाहारः यः अच् स स्वरितसंज्ञो भवति इति अपरिष्कृतः अयं सूत्रार्थः। तर्हि परिष्कृतः सूत्रार्थः कः भवेत्? तस्य उपरि आक्षेपं करोति। एवं यदि सूत्रार्थः वर्ण्यते उदात्त अनुदात्त स्वरसमाहारः यः अच् स्वरितसंज्ञो भवति इति सूत्रार्थः यदि क्रियते तर्हि तत्र महान् दोषः स्यात्। दोषः कः? उदात्तानुदात्त शब्दौ अज्विशेषयोः संज्ञे, एवं वा? एवं गुणविशिष्टस्य अचः उदात्त इति संज्ञा, एवं गुणविशिष्टस्य अचः अनुदात्त इति संज्ञा। एवं उदात्तानुदात्त शब्दौ तावत् अज्विशेषयोः संज्ञे इत्युक्तम्। संज्ञा हि प्रदेशेषु उच्चारिताः संज्ञिनं प्रत्याययन्ति। ताभ्याम् इह अनुवृत्ताभ्याम् उदात्त अनुदात्तयोः अचोः उपस्थापितयोः प्रत्ययः ज्ञानं कस्य भवति इति चेत् अचोः ज्ञानं भवति। समाहारः इति उच्यते। कयोः समाहारः इति चेत् अचोः समाहारः इत्येवं कृत्वा तत्र ज्ञानं भवति। उदात्तगुणविशिष्टस्य अचः अनुदात्तगुणविशिष्टस्य अचः अनयोः परस्परं समाहारः इति अचोः उपस्थितिः भवति। तस्मात् समाहारात्मकस्य अचः स्वरितसंज्ञा विधीयेत। समाहारशब्दश्च समाहरणं समाहारः इति भावसाधनोऽयं लोके समुदाये रूढः। समाहरणं या प्रक्रिया वर्तते समाहरणं समाहरणम् इति भावसाधनः अयं लोके दृश्यते। अतः अत्र महान् दोषः स्यात्। न च उदात्तानुदात्मकः कश्चित् अच् समुदायः सम्भवति, ततश्च संज्ञिनः असम्भवात् संज्ञा अपि न स्यात्। एवम् उदात्तगुणयुक्तः अच् अनुदात्तगुणयुक्तः अच् अनयोः समाहरणम् इति कश्चन स्यात् प्रक्रिया। काचित् एवं प्रक्रिया स्यात्, तदा स्वरितः इति संज्ञा भवति। एवं कुत्रापि न दृश्यते। यद्येवं तर्हि संज्ञा अपि न स्यात्। संज्ञी नास्ति इति कारणेन संज्ञा अपि न स्यात्। अवगतं वा? अतः एतत् सर्वं मनसि निधाय एतादृशः नाम इत्युक्ते अस्माकं शास्त्रे किम् उक्तमस्ति, यत्र यत्र संज्ञाकरणम् अस्ति प्रदेशेषु उच्चारिताः संज्ञाः संज्ञिनं प्रत्याययन्ति इत्यस्मिन् अंशे अयं दोषः। इत्युक्ते अत्र अनुवर्तमानस्य उदात्त इति पदस्य संज्ञी इति अर्थः यदि भवति तदा दोषः। अनुवर्तमानस्य अनुदात्तः इति पदस्य संज्ञी इत्यर्थः
तदा दोषः। लोके प्रसिद्धः यः उदात्तः गुणः अनुदात्तः गुणः इति एवम् अर्थः स्वीक्रियते तर्हि तत्र दोषः नास्ति। इत्युक्ते अस्मिन् अंशे द्वितीयांशे संज्ञाः प्रदेशेषु उच्चारिताः सन्धिनं प्रत्यायन्ति इत्यस्मिन् अंशे अयं दोषः भवति। अतः अस्य दोषस्य वारणं कर्तव्यम्। अतः करोति। एतत् सर्वं तत्र न्यासे उक्तं वर्तते। इदानीं परिष्कृतं सूत्रार्थं वर्णयति। सामर्थ्याच्च अत्र लोकवेदयोः प्रसिद्धौ गुणौ एव अथवा वर्णधर्मौ एव उदात्तानुदात्तौ गृह्येते न अचौ। अवगतं वा? सामर्थ्यात्, सामर्थ्यं नाम कीदृशं सामर्थ्यम्? अत्र संज्ञा अस्ति परन्तु संज्ञी न संभवति। उदात्त गुणयुक्तः अच् अनुदात्त गुणयुक्तः अच् अनयोः समाहरणम् अथवा अनयोः समाहारः इति कुत्रापि न दृष्टः। अतः तादृशस्य समाहारस्य असम्भवात् सामर्थ्यात् अत्र लोकवेदयोः प्रसिद्धः यः गुणः वर्तते, उदात्तगुणः अनुदात्तगुणः, तयोः अत्र ग्रहणं कर्तव्यं, न तु अचः। एवं सामर्थ्याच्च अत्र लोकवेदयोः प्रसिद्धौ गुणावेव उदात्तान् गृह्येते न अचौ। अवगतम्? इत्युक्ते अन्येषु स्थलेषु सर्वदा संज्ञिनः उपस्थितिः भवति, किन्तु अत्र तत्र केवलं गुणस्य अपेक्षा कर्तव्या। इत्युक्ते तत्र यदि अत्रापि संज्ञिनः प्रत्यायनं क्रियते, संज्ञिनः प्रत्ययः भवति, तर्हि महान् दोषः। यतोहि तत्र समाहारः यदस्ति तावत् गुणोर्मध्ये समाहारः भवति, न तु द्रव्याणां समाहारः। स्पष्ट। सामर्थ्यात् का क्या मतलब है? सामर्थ्यात् का ये ही मतलब है कि अगर आप उदात्त शब्द से आप अगर अच को ही ले लेते हैं, अनुदात्त शब्द से अच को ही ले लेंगे, तो दो अचों का समाहार कहीं होता नहीं है। दो उदात्त इस शब्द से जानने वाला जो अच, अनुदात्त इस शब्द से जानने वाला जो अच, इन दोनों का समाहरण होता नहीं है। हाँ, तो इस कारण स्वरितः यह संज्ञा किसी का हो ही नहीं सकता। तो अब संज्ञाकरण तो कर रहे हैं आप, परंतु संज्ञी तो है ही नहीं कोई, तो ये सामर्थ्य बन गया। तो उदात्त अनुदात्त शब्द जो है सामर्थ्यात् संज्ञिनं न प्रत्यायन्ति अपितु लोक प्रसिद्धौ यो गुणौ स्तः तयोः प्रत्यायको भवतः। अवगतम्? इदानीं परिष्कृतं सूत्रार्थं पश्यामः। आवृत्तिः तौ वर्णधर्मौ समाह्रियेते यस्मिन् अचि तस्य स्वरितः इति एषा संज्ञा विधीयते। लोक प्रसिद्धयोः उदात्तानुदात्तयोः ग्रहणं कर्तव्यं, न तु अचः इति उक्तं। सामर्थ्यादत्र लोकवेदयोः प्रसिद्धौ गुणावेव उदात्तानुदात्तो गृह्येते न तु अचौ। इदानीं तौ वर्णधर्मौ समाह्रियेते, उदात्तानुदात्तौ समाह्रियेते यस्मिन् अचि तस्य स्वरितः इत्येषा संज्ञा विधीयते। इदमेव दीक्षितैरपि उच्यते। उदात्तत्व अनुदात्तत्व इत्येतद् वर्णधर्मो यत्र समाह्रियेते इति। समाहारस्वरितः इति सूत्रस्य अर्थः कथं वर्णितः दीक्षितैः इति चेत् एवमेव वर्णितः। उदात्तत्व अनुदात्तत्व वर्णधर्मो समाह्रियेते यस्मिन् अचि सः स्वरितसंज्ञो भवति इति दीक्षितैरपि एवमेव व्याख्यानं क्रियते। तत्र उदात्तत्वम् अनुदात्तत्वम् इति तस्य वर्णधर्मस्य समाहरणम् उक्तं, न तु वर्णस्य इयं संज्ञा इति। अवगतं वा? तौ वर्णधर्मो समाह्रियेते यस्मिन् अचि तस्य स्वरितः इत्येषा संज्ञा विधीयते इति सूत्रार्थः।
अयं सूत्रार्थः तावत् परिष्कृतः। आदौ यः प्रदर्शितः आसीत् सः अपरिष्कृतः सूत्रार्थः। इदानीम् उदाहरणानि। एकमुदाहरणं शक्यम् इत्येकमुदाहरणं। द्वितीयं कन्या सामान्यः क्व इति चत्वारि उदाहरणानि। यत्र शिक्यं कन्या सामान्यः क्व एषु शिक्यम् इति आदौ पश्यामः। शिक्यम् इति किम् अस्ति, कथं भवति अत्र इति। शिक्यम् अत्र स्रंस इति धातुः वर्तते। स्रंस धातोः यत् इति प्रत्ययः विधीयते, तस्य यत् प्रत्ययस्य कित्वं कुट् इति आगमः, तस्य स्रंस इति धातोः शी इति आदेशश्च, एतत् सर्वं क्रियते। स्रंसेः शी कुट् किच्च इति औणादिकं सूत्रमिदं। तत्र स्रंस धातोः परे यत् इति प्रत्ययः भवति। स्रंसतेः यत् प्रत्ययः कुड् आगमः, कित्वं च तस्य यत् प्रत्ययस्य, स्रंसतेः शी इति आदेशश्च भवति। किं किं जातम् इदानीं? स्रंस इति धातोः स्थाने शी इति आदेशः, यत् इति प्रत्ययः, कुट् इति मध्ये आगमः। एवं स्थिते यत् प्रत्ययः कीदृशः अस्ति? तकारः इत् अस्ति, एवं वा? तकारः इत्संज्ञकः वर्तते अत्र। अतः प्रत्ययः परश्च आद्युदात्तश्च इति यकारोत्तर अकारस्य उदात्तत्वे प्राप्ते तस्य बाधकं सूत्रमेकम् अस्ति, तित्स्वरितम् इति। षष्ठाध्यायस्य प्रथमपादस्य इदं सूत्रं, तित्स्वरितम् इति। तित्स्वरितमिति सूत्रं तावत् प्रत्ययस्वरस्य अपवादसूत्रं। प्रत्ययः परश्च आद्युदात्तश्च इति आद्युदात्तश्च इति सूत्रस्य अपवादसूत्रमिदं, तित्स्वरितम्। यदि प्रत्ययः तित् भवति, तकार इत्संज्ञकः भवति, तर्हि सः उदात्तं बाधित्वा तत्र स्वरितो भवति इति सूत्रार्थः। अवगतम्? आम्। इदानीम् अग्रे किं किं भवति? अयं यत् प्रत्ययः कित् च भवति, अतः अस्य गुणो न। एवं वा? गुणो न भवति। शी इति इकारस्य गुणः न भवति। ककारः एवमेव, कुट् इति ककारस्य कुट् इति आगमस्य ककारः अवशिष्यते। शिक् य शिक्य, शिक्यम्। अस्मिन् स्वरिते अस्य अकारस्य स्वरिते कृते कैसे हुआ? हाँ जी, कित कैसे हुआ? कित कैसे हुआ? कित आदेश कर रहे हैं यहाँ पर। स्रंसे है शी कुट किच्च, कित्वत अनुदेश किया जा रहा है। अच्छा अच्छा, ओके। यत् प्रत्ययः कित् नास्ति तस्य अतिदेशः क्रियते, किच्च भवति इति। इदानीम् अस्य स्वरिते कृते यः अवशिष्टः स्वरः अस्ति इकारः, तस्य अनुदात्तं पदमेकवर्जम् इति सूत्रेण अत्र अनुदात्तता भवति। शिक्यम् इति, शिक्यम् इति प्रयोगः। अवगतम्? अवशिष्टस्य अनुदात्तता। यकारोत्तरे अकारे स्वरिते कृते अनुदात्तं पदमेकवर्जम् इति अवशिष्टस्य अनुदात्तता। शिक्यम्। शिक्यम् इत्यस्य शब्दस्य कः अर्थः इति चेत् द्रव्यरक्षणार्थ रज्जुमयः आधारविशेषः कश्चन, स्याक्। द्रव्यरक्षणार्थं यः रज्जुमयः आधारविशेषः, जूट् बैग्स् भवन्ति, ते अत्र शिक्यम् इति पदेन उच्यन्ते। शिक्यम्। अवगतम्? यतो महोदय, यतो नावः एषः सूत्रः यत् विषये अस्ति वा? आम्, सत्यं सत्यं। यतो नावः नौ शब्दस्य किमपि तं, यतो नावः अस्ति,
परन्तु अत्र विषये नास्ति, अत्र विषये यद्विषये अस्ति। यत्र हा यद्विषयकमस्ति, यत् प्रत्ययविषयकमस्ति, परन्तु अत्र तस्य सम्बन्धः नास्ति। अस्तु, शिक्यम्, अन्यत् कन्या। कन्या इति द्वितीयम् उदाहरणम्। अत्र कनदीप्तौ इति धातुः। कनदीप्तौ इति धातोः अग्न्यादयश्च इति एकम् उणादिसूत्रमस्ति। तस्मात् यत् इति प्रत्ययः भवति। कनधातु तावत् अग्न्यादिगणे पठितः, तस्मात् यत् प्रत्ययः भवति। कन् यत् किं भवति? कन्या। एवं वा? कन् यत् तित्स्वरितम् इति यकारस्य स्वरितता। स्वरिते कृते अयं धातुस्वरः वर्तते। ककारः, ककारोत्तरः अकारः, अकारः सः धातुस्वरेण उदात्तः। धातुस्वरेण उदात्तो नाम प्रकृत्या अयम् उदात्तः वर्तते। इ अयं ककारः, ककारोत्तरः अकारः। ककारोत्तरस्य अकारस्य उदात्तता, यकारोत्तर अकारस्य स्वरितता। तित्स्वरितम् इति स्वरितः कृतः। इदानीम् अग्रे किं भवति? क का अनुदात्त हो जाएगा। क्यों? वो है ना पदम एकम, अनुदात्तम पदम एकम वर्जम। अनुदात्तं पदम् एकवर्जम् इति सूत्रेण तत्र ककारस्य अनुदात्तता भवति। तस्य एतन्मध्ये टाप् इति अपरः प्रत्ययः विधीयते। अनुदात्तौ सुप् नाम टाप्, अजात्यतश्टाप् इति टाप् प्रत्ययः। अयं टाप् प्रत्ययः पुनः उदात्तः स्यात्, तं बाधित्वा अनुदात्तौ सुप्पितौ इति पित् अस्ति इति कारणेन टाप् प्रत्ययः पित् अस्ति, अतः अयम् अनुदात्तः वर्तते। इदानीं क इत्यत्र उदात्तः, य इत्यत्र स्वरितः, टाप् इति अनुदात्तः। त्रैस्वर्यं दृश्यते अत्र। अग्रे किं भवति? एकश्रुति भवति। तथा नास्ति। इदानीं प्रक्रिया किमस्ति? टाप् प्रत्यये परे यकारोत्तरस्य अकारस्य लोपः क्रियते वा? यस्येति च। भवति वा तथा? यस्येति च इति सूत्रं किं वदति? भसंज्ञके परे भसंज्ञा अस्ति वा टाप् प्रत्यये परे? भसंज्ञकस्य अङ्गस्य तद्धिते ईति च परे किं भवति? वयं तद्धितोऽपि नास्ति खलु, तर्हि यस्येति च नास्ति। अत्र तु एकादेशः। क्षम्यताम्। टाप् भसंज्ञकः नास्ति खलु? हाँ, टाप् तु भसंज्ञा, टाप् परे पूर्वस्य भसंज्ञा अस्ति, परन्तु अयं तद्धितः नास्ति। क्षम्यताम्, यस्येति च इति सूत्रम् अत्र प्रत्यये परे तद्धिते। ईति तद्धिते परे च। ईकारादौ तद्धिते परे एवमस्ति क्रमः। क्षम्यताम्, अत्र यस्येति च इति सूत्रं नास्ति। भवतु, अत्र एकादेशः क्रियते। स्वरितस्य आकारस्य च मध्ये एकादेशश्च भवति। एवम् आद्युदात्तत्वे प्राप्ते अयम् अत्र ककारः उदात्तः, अनयोर्मध्ये यकार आकारयोर्मध्ये एकादेशः भवति। एवं वा? यस्येति च नास्ति, वस्तुतः अत्र अकार आकारयोर्मध्ये एकादेशः भवति। इदानीम् एकादेशः अकार आकारयोर्मध्ये न केवलम्, अपि तु स्वरितानुदात्तयोर्मध्येपि अस्ति। एवं वा? नहीं, ये समझ नहीं आया। हाँ, पुनः बताएंगे। कन्या और आप, टाप, टाप का आ, कन्या शब्द का जो आकार और टाप प्रत्यय का आकार, आप क्या करते हैं? यस्य च लोप नहीं है, हमने तो ये गलत लिख दिया। तो यहाँ पर एक आदेश हो रहा है। एवं वा? अकार और आकार का एक आदेश। अतो गुणे से या अकस्वर्ण
अकसवर्णे दीर्घ। हा अकस्वर्णे दीर्घ इति सूत्रेण अत्र एकादेशः क्रियते। इदानीम् एकादेशः केवल अकार आकारयोर्मध्ये नास्ति, केवलयोः अकार आकारयोर्मध्ये एव नास्ति, अपि तु स्वरित अनुदात्तयोर्मध्ये अस्ति, एवं वा? क्योंकि आम यत् प्रत्यय जो है वो वर्णपूर्ण स्वरित है और आकार जो है वो अनुदात है, अनुदातो सुप्पितो से। तो अकार और आकार का एक आदेश केवल अकार और आकार का नहीं, अपितु स्वरित और अनुदात का भी बीच में हो रहा है। राइट राइट। तो इदानीम् एकादेशः कीदृशः स्यात्? किं स्वरितः स्यात्, अनुदात्तः स्यात् इति शङ्कायाम् इदं सूत्रमस्ति। तिल्य शिक्य मर्त्य काश्मर्य धान्य कन्या राजन्य मनुष्याणाम् अन्तः, एक फिट सूत्र है। पंच उपदेशाः सन्ति, उपदेशपञ्चकम् इति उच्यते। अष्टाध्यायी, धातुपाठः, लिङ्गानुशासनं, गुणादिकोशः, फिट् सूत्रम् इति। तत्र फिट् सूत्रमिति तावत् स्वरविषयकं तत्। तत्र एतेषां शब्दानाम् अन्तः उदात्तो भवति अथवा अन्तःस्वरितो भवति इति, एतेषाम् अन्तःस्वरितः भवति इति उक्तं वर्तते। तेन कन्या इत्यत्र योऽयम् एकादेशः क्रियते स किं स्वरितः स्यात् अथवा अनुदात्तः स्यात् इति जिज्ञासायाम् इदं सूत्रं किं वदति? एतेषां शब्दानाम् अन्तिमः यः अच् सः स्वरितो भवति इति उच्यते। अयम् अनयो अकार आकारयोर्मध्ये एकादेशः सः स्वरितो भवति। तेन किं भवति? ककारोत्तरस्य कारस्य अनुदात्तता भवति। अनुदात्तं पदमेकवर्जम्। कन्या इति प्रयोगः अवगतम्? आम् अस्तु। सामान्यः इति तृतीयम् उदाहरणम्। यः सामवेदे साधुः सः सामान्यः इति भवति। सामनि साधु, तत्र साधुः इति तद्धितसूत्रमेकं वर्तते। तत्र साधुः प्रतिजनादिभ्यः खञ् इति एवं कृत्वा तत्र क्रमः। तत्र साधुः इत्यस्मात् सूत्रात् तत्र यत् प्रत्ययः विधीयते। सामनि साधुः इत्युक्ते सामवेदे यः साधुः सः सामान्यः इति। सामन् यत् इति एवं स्थिते तत्र साधुः इति यत् प्रत्ययः तस्य तित्स्वरितम् इति। सामन् यत् सामान्य, महती प्रक्रिया नास्ति। सामान्य, अत्र यत् प्रत्ययः तित् अस्ति, अतः तित्स्वरितम् इति सूत्रेण स्वरितः जायते। अवशिष्टस्य अनुदात्तता, अनुदात्तं पदमेकवर्जं, सामान्यः इति। अवगतम्? आम् इदानीं क्व, क्व इति शब्दः कुत्र प्रयुज्यते? कुत्र इत्यस्मिन् अर्थे क्व, एवं वा? कुत्र, कस्मिन् इत्यस्मिन् अर्थे क्व इति शब्दः प्रयुज्यते। किं शब्दात्? सप्तमी विभक्तिः नि। अग्रे किं भवति? अत् इति प्रत्ययः विधीयते। किमोत् इति सूत्रम्। किमः अत्, सप्तम्यन्तात् किम् इति प्रातिपदिकात्, सप्तमी समर्थात् किं प्रातिपदिकात् किं भवति? अत् इति प्रत्ययः भवति। अत् प्रत्ययः तित् अस्ति, अतः सः स्वरितो भवति। अग्रे किं नि अत् इति स्थिते सुपो धातु प्रातिपदिकयोः इति सुपः लुक् भवति। किम् अ इति स्थितिः। अग्रे क्वाति इति एकं सूत्रम्। क्व इति आदेशः भवति कदा? अतिपरे, अत् प्रत्यये परे क्व किं शब्दस्य क्व इति आदेशः भवति। अवगतम्? यस्ते यदि च इति अत्र अकारस्य लोपः भवति।
किम् इति अकारस्य लोपः भवति अतो लोपः अयं तद्धितप्रत्ययः अतः तस्मिन् परे यस्य इति च इति अकारलोपः भवति इदानीं क्व इति रूपम् अवगतम् ये जो अत प्रत्यय किम नी और अत प्रत्यय क्यों आ रहा है? सप्तम्यन्तात् किम प्रातिपदिक किम शब्द होना चाहिए वो कैसा हो वो प्रातिपदिक सप्तम्यंत हो अब सप्तम्यंत प्रातिपदिक के बाद अत प्रत्यय होता है जैसे सप्तम्यास्त्रल ओके ये तद्धित प्रत्यय पंचम्यास्तसिल हाँ पंचम्यास्तसिल सप्तम्यास्त्रल कुत्र तत्र इसमें अधिकरण का जो अर्थ हो रहा है कस्मिन् ये अत देशे प्रत्यय तद्धित प्रत्यय ये अत प्रत्यय हाँ जी हाँ जी हाँ जी हाँ जी अच्छा तद्धित प्रत्यय किमोत् किमः अत् इति सूत्रं किमोत् अवगतम् हाँ अस्तु इदानीं स्वरितप्रदेशाः कुत्र कुत्र तित्स्वरितम् इत्येवम् आदयः तेन समाहारस्वरितः इति सूत्रम् अस्माभिः ज्ञातम् इदानीं समाहारस्वरितः इति उक्तं समाहारः इत्युक्ते मिक्सिङ्ग् अस्ति समाहारः इत्युक्ते मिक्स् तत् द्विविधं दृष्टम् एकस्तावत् तिलतण्डुलानां समाहारः दृष्टः कीदृशं भवति एवं भवति यत्र वयं विभागं कर्तुं शक्नुमः अत्र अत्र तिलांशाः सन्ति अत्र अत्र तण्डुलांशाः इति एवं वा तण्डुल तिलधानाः अत्र अत्र सन्ति अन्यत्र तण्डुलाः इति कृत्वा अत्र एतादृशः अपि मिश्रणं दृश्यते यत्र पुनः प्रविभक्तुं शक्नुमः वयम् एतादृशः अपि समाहारः दृश्यते मिक्सिङ्ग् एतादृशमपि दृश्यते अन्यः अपरः समाहारः वर्तते यत्र क्षीरदुग्धयोः समाहारः अनयोः समाहारः कीदृशः भवति एवमेव दृश्यते यत्र वयं पुनः पृथक् कर्तुं वयं न पारयामः एकवारं सम्मिश्रणं जायते तर्हि तत्र पृथक्करणं न शक्यते एवं वा इदानीम् उदात्तानुदात्तयोः समाहारः स्वरितः इत्युक्तं किं तत् दुग्धक्षीरवत् समाहारः भवति वा अथवा तिलतण्डुलवत् समाहारः अस्ति वा किं तत्र पुनः प्रविभागः कर्तुं शक्यते वा न शक्यते वा इति आक्षेपः अवगतं वा शङ्का तदेव उच्यते अत्र समाहारस्वरितः इति उक्तं परन्तु समाहरणं किं तिलतण्डुलवत् उत दुग्धक्षीरवत् इत्युक्ते प्रविभागः शक्यते वा कर्तुम् अथवा अशक्यते वा न शक्यते वा इति तत्र आक्षेपस्य आशयः इति जिज्ञासायाम् उच्यते तस्यादित उदात्तम् अर्धह्रस्वम् तस्यादित उदात्तम् अर्धह्रस्वम् इदं विशिष्टं सूत्रं न इदं संज्ञासूत्रं न इदं परिभाषासूत्रम् इदं तावत् स्वरितस्य व्याख्यासूत्रमिदं विशिष्टं सूत्रमिदं तस्य आदितः उदात्तम् अर्थह्रस्वं तस्य कस्य स्वरितस्य आदितः उदात्तम् अर्धह्रस्वम् इति उच्यते पदच्छेदः कथं पश्यामः तस्य इति षष्ठी विभक्तिः एकवचनम् आदितः इति अव्ययम् उदात्तम् इति एकवचनं प्रथमाविभक्तौ एकवचनम् अर्धह्रस्वम् इति प्रथमाविभक्तिः एकवचनम् एवं तत्र पदविभागः क्रियते तस्य आदितः उदात्तम् अर्धह्रस्वम् आदितः इति पदं कथं निष्पद्यते आदितः तसिल है ना सत्यं सत्यं साधु आदौ इति आदितः सप्तम्यन्तात् तसिः
पञ्चम्यन्तात् तसिल् भवति। ओके अत्र तावत् सप्तम्यन्तात् तसिल् तसिः। सप्तम्यन्तात् तसिः आदौ इत्यस्मिन् अर्थे आदितः, न तु आदेः इति कृत्वा आदितः। अत्र तावत् आदौ इत्यस्मिन् अर्थे आदितः, आदिमभागे इत्यर्थः। आदौ इति आदितः, सप्तम्यन्तात् तसिः। अर्धह्रस्वम्, अर्धह्रस्वं नाम कीदृशं पदमिदं? समासः कथम्? कर्मधारय है ना? न, अत्र एकदेशसमासः। ह्रस्वशब्दः उभयलिङ्गः वर्तते। ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रे ह्रस्वः इति पुल्लिङ्गे दृश्यते, ह्रस्वं लघु इत्यत्र नपुंसकलिङ्गे च दृश्यते। अतः अयं ह्रस्वशब्दः उभयलिङ्गः। अत्र तावत् नपुंसकलिङ्गस्य ग्रहणं कृतं, ह्रस्वं लघु। इदानीं ह्रस्वस्य अर्धम् इति अर्धह्रस्वम्। ह्रस्वस्य अर्धम् इति अर्धह्रस्वम्। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रेण अत्र परवल्लिङ्गता क्रियते। समासः कस्मात् सूत्रात्? द्वितीयाध्यायस्य द्वितीयपादस्य द्वितीयसूत्रं। किं तत्? 222 अर्धम नपुंसकम। अर्धं नपुंसकं साधु। अस्मात् सूत्रात् अत्र समासः क्रियते। अवगतं वा? तत्र पूर्वतनसूत्रं किमस्ति? पूर्वपराधरोत्तरमेकदेशनेकाधिकरणे इति एकस्मिन् अधिकरणे तत्र एकदेशे एकाधिकरणे इति कृत्वा तत्र समासः विधीयते। एकदेशसमासः पूर्वावयवः उत्तरावयवः न पश्चिमावयवः इत्यस्मिन् अर्थे पश्चिमभागः इत्येवं च। एवं च अत्र ह्रस्वस्य अर्धभागः इति अर्थः। ह्रस्वस्य अर्धभागस्य अर्धम्, अर्धं ह्रस्वम्। ह्रस्वस्य अर्धम् इति अर्धह्रस्वम्। अर्धशब्दस्य पूर्वनिपातोऽपि भवति। ह्रस्वस्य अर्धम् इति अर्धह्रस्वम्। अस्तु, इदानीम् उदात्तानुदात्तस्वरसमाहारः स्वरितः इत्युक्तं तत्र न ज्ञायते कस्मिन् अंशे उदात्तः कस्मिन् अनुदात्तः, कियान् वा उदात्तः कियान् वा अनुदात्तः इति ज्ञायते वा? अस्य सूत्रस्य आवश्यकता किमस्ति? किमर्थमिदं सूत्रम् उक्तम् इति चेत् उदात्तानुदात्तस्वरसमाहारः स्वरितः इत्युक्तं, परन्तु तत्र कस्मिन् अंशे उदात्तः भवति कस्मिन् अंशे अनुदात्तः भवति, पूर्वभागे उदात्तः परभागे अनुदात्तः इत्येवं वा, अथवा तद्विपरीतं वा, अथवा कियान् अंशः अर्धार्धभागः भवति वा, अथवा पादभागः उदात्तः अन्यो भागः अवशिष्टः भागः 3/4 यदस्ति तत् अनुदात्तः इति एवं वा, तत्र कियान् वा उदात्तः कियान् वा अनुदात्तः इति न ज्ञायते। तदुभयम् अनेन आख्यायते। तदुभयं नाम कस्मिन् अंशे उदात्तः भवति कस्मिन् अंशे अनुदात्तः इत्यपि व्याख्यानं करोति। कियान् भागः उदात्तः भवति कियान् भागः अनुदात्तः भवति इत्यपि अनेन सूत्रेण ज्ञातुं वयं पारयामः। सूत्रार्थः किं? तस्य स्वरितस्य आदौ अर्धह्रस्वम् उदात्तं परिशिष्टम् अनुदात्तं। तस्य स्वरितस्य तस्यादित उदात्तम् अर्धह्रस्वम् इति उच्यते। तस्य इत्युक्ते स्वरितस्य, आदितः तस्यादितः। तत्र आदितः इति शब्दस्य व्याख्यानं क्रियते आदौ।
अर्धह्रस्वम् अर्धह्रस्वं किम् उदात्तं भवति अर्धह्रस्वम् उदात्तं भवति इति चेत् परिशिष्टम् अवशिष्टम् अवशिष्टं किं भवति अनुदात्तं भवति अर्धह्रस्वं कीदृशः अयं व्यवहारः इति चेत् ह्रस्वस्य अर्धभागस्य अर्धह्रस्वम् इति व्यवहारः क्रियते अत्र तावत् ह्रस्वशब्दस्य प्राधान्येन व्यवहारः नास्ति अप्राधान्यव्यवहारः यतः अर्धह्रस्वम् इति शब्दस्य अर्धमात्रा इत्यर्थः ह्रस्वस्य अर्धभागः कः भवति एकमात्राकालस्य ह्रस्वम् इति संज्ञा अस्ति एवं वा तस्य अर्धभागः इति चेत् अर्धमात्राकालः इति तस्य अर्धमात्राकालस्य अर्धमात्राकालः उदात्तो भवति स्वरितये अर्धमात्राकालः उदात्तो भवति अवशिष्टः कालः अनुदात्तं भवति अनुदात्तो भवति अवगतं वा स्वरितोच्चारणं यत्र भवति अथवा स्वरितः कथं भवति इति चेत् तत्र स्वरिते अर्धमात्राकालः तावत् उदात्तः अवशिष्टः कालः तावत् अनुदात्तः इति ह्रस्वग्रहणम् अतन्त्रं सर्वेषाम् एव ह्रस्वदीर्घप्लुतानां स्वरितानाम् एष स्वरविभागः इत्युक्ते अर्धह्रस्वम् इति उच्यते ह्रस्वस्य अर्धभागः किं भवति उदात्तो भवति अवशिष्टः भागः अनुदात्तः भवति इति अयं विवेकः ह्रस्वविषये उक्तः दीर्घाणां का गतिः प्लुतानां का गतिः इति जिज्ञासायाम् उच्यते ह्रस्वग्रहणम् अतन्त्रं प्रधानं नास्ति अर्धमात्राकालः इति अर्थस्य अपेक्षा अस्ति तदर्थं हर्तह्रस्वम् इति उक्तं वस्तुतः सर्वेषामेव ह्रस्वदीर्घप्लुतानां स्वरितानां स्वरिताः ये ह्रस्वाः सन्ति स्वरिताः ये दीर्घाः सन्ति स्वरिताः ये प्लुताः सन्ति तेषां सर्वेषाम् अयं स्वरविभागः क्रियते अर्धमात्राकालः उदात्तः भवति अवशिष्टः कालः तावत् अनुदात्तः भवति इति उदाहरणेन द्रष्टुं शक्नुमः ओके ह्रस्वग्रहणम् अतन्त्रं किमर्थम् अक्तपरिमाणस्य ह्रस्वः इति संज्ञा एकमात्राकालिकस्य ह्रस्वः इति संज्ञा अक्तपरिमाणं वर्तते अक्तं नाम मेजर्ड इति अर्थः एवं विशिष्टस्य एवं रीत्या परिमितस्य ह्रस्वः इति संज्ञा क्रियते तस्य अर्धभागः उदात्तः इति उच्यते उदात्तम् अर्धह्रस्वम् इति उच्यते इत्युक्ते ह्रस्वस्य अर्धभागः उदात्तो भवति इति उच्यते यद्येवं दीर्घप्लुतौ स्वरितौ न स्याताम् कुतः न हि दीर्घप्लुतयोः अर्धभागस्य ह्रस्वसंज्ञा अस्ति एवं वा दीर्घः कस्य नाम कस्य संज्ञा दीर्घः इति द्विमात्राकारः यस्य वर्णस्य भवति सः दीर्घः इति उच्यते एवं वा द्विमात्राकालस्य दीर्घस्य अर्धभागः कः एकमात्राकालः तस्य ह्रस्व इति संज्ञा अस्ति वा दीर्घे विद्यमानस्य एकमात्राकालस्य ह्रस्वः इति संज्ञा अस्ति वा तथा व्यवहारः अस्ति वा दीर्घ का जो आधा हिस्सा है जो एकमात्रा काल है उसको हम कहीं भी ह्रस्वः इस शब्द से व्यवहार करते हैं नहीं करते हैं तो उसका जो आधा होगा अर्ध ह्रस्व यानी आधा मात्रा ये तो संभव ही नहीं है एवं वा तो ह्रस्व का जो आधा हिस्सा है वो उदात्त होगा ऐसा कहने से दीर्घ और प्लुतों में स्वरित का व्यवहार नहीं कर पाएंगे क्यों क्योंकि दीर्घ और प्लुत के जो आधा अथवा एकमात्रा काल है उसको हम ह्रस्व ये संज्ञा करते ही नहीं है तो उसका आधा हिस्सा आधा मात्रा काल ये तो आएगा ही नहीं है ना
अतः ह्रस्वग्रहणम् अतन्त्रं प्रधानं नास्ति। अतः अत्र ह्रस्वग्रहणम् अतन्त्रम्, अतन्त्रं नाम अप्रधानम्, अप्रधानं नाम अविवक्षितं, विवक्षितं नास्ति। तर्हि किं विवक्षितमस्ति इति चेत् अर्धमात्राकालस्य उपलक्षणार्थम् उपयुक्तम्। यदि ह्रस्ववर्णः भवति तस्य अर्धभागः, सः अर्धभागः कियान् कालः भवति तत्र इति चेत् अर्धमात्राकालः भवति। ह्रस्वस्य अर्थः इत्युक्ते अर्धमात्राकालः, एवं वा? तावान् कालः उदात्तो भवति, अवशिष्टः कालः अनुदात्तः भवति सर्वेषां ह्रस्वदीर्घप्लुतानाम् इति वक्तुम् अत्र अर्धह्रस्वम् इत्युक्तं। वस्तुतः ह्रस्वशब्दस्य तत्र विवक्षा नास्ति। अवगतं वा? यथा काकेभ्यः दधिरक्ष्यताम् इत्यत्र काकाः, काकेभ्यो दधिरक्ष्यताम् इत्यस्य कः अर्थः? अत्र दधि स्थापितं वर्तते, काकाः अत्र आगत्य तत्र तम् अपहरन्ति वा अथवा किमपि तं दूषयन्ति, दधि दूषयन्ति। अतः काकेभ्यः दधि रक्ष्यताम् इति एकस्य बालकस्य निर्देशः जातः मात्रा। इदानीं स काकान् वारयति, अन्यान् न वारयति चेत् तर्हि दोष एव खलु। आपने तो कौन से दधि को रक्षण करने के लिए कहा था, बिल्ली के बारे में तो आपने कहा नहीं था। ऐसा अगर कह दे तो काकेभ्यः दधि रक्षताम् इत्युक्ते काकाः किं प्राधान्यं न खलु। रक्षणक्रिया प्राधान्यं। हाँ, एग्जैक्टली, रक्षणं प्रधानं, सर्वेभ्यः रक्षणं कर्तव्यं। केभ्यः केभ्यः इति चेत् काकेभ्यः इत्युक्तं। काकेभ्यः इत्यत्र यद्यपि काकशब्दस्य उपयोगः अस्ति, परन्तु काकशब्दः प्रधानः नास्ति, एवं वा? काकाः न प्रधानं, सर्वे ये बाधकाः सन्ति, रक्षणप्रतिरोधकाः सन्ति, ते सर्वे, एवं वा? एवम् अत्रापि ह्रस्वग्रहणम् अतन्त्रं। ह्रस्वशब्दस्य उपयोगः यद् कृतम् अर्धह्रस्वम् इत्यत्र, तत्र ह्रस्वशब्दः प्राधान्येन उपयुक्तः नास्ति। अवगतं वा? अस्तु, पुनः वृत्तिं पश्यामः। शिक्यम्, अस्य सूत्रस्य किमपि उदाहरणं नास्ति। यत्र यत्र उदाहरणं प्रदर्शितं स्वरितस्य तस्य व्याख्यानं करोति इदं सूत्रं, व्याख्यासूत्रमिदं। षड्विधं सूत्रलक्षणम् इत्युक्तम्, इदानीम् इदं सप्तमविधं व्याख्यासूत्रमिदम्। अन्यत्र विहितः स्वरः स्वरितः, तस्य व्याख्यानं करोति। शिक्यम् इत्यत्र, शिक्यम् इत्यत्र स्वरितः कस्य अस्ति? स्वरितगुणः, अथवा स्वरित इति संज्ञा यकारोत्तरस्य अस्ति, एवं वा? शिक्यम् इत्यत्र अकारः स्वरितगुणयुक्तः। अयम् अकारः एकमात्रा कालिकः, एवं वा? अकारः एकमात्रा, तस्य अर्धभागः इत्युक्ते अर्धमात्राकालः किं भवति? आदितः उदात्तो भवति, अपरार्धः अपरार्धमात्रा अनुदात्ता भवति। अवगतं वा? केचन काशिकाकाराः किं वर्णयन्ति? अपरार्धः वर्तते खलु, अपरार्धमात्रा अनुदात्ता। क्वचित् सा एकश्रुतिरपि श्रूयते, एकश्रुतिर्वा अनुदात्तस्वरः तत्र श्रुतिपथं न आयाति। क्वचित् श्रोतुं न शक्नुमः वयम्, अनुदात्तस्वरस्य श्रवणं कर्तुं न शक्यते, केवलस्य उदात्तस्य एव श्रवणं भवति। अनुदात्तस्य पार्थक्येन श्रवणं कर्तुं न शक्नुमः वयम्। ह्रस्वे तावत्, दीर्घे तावत् भवति। दीर्घस्वरः उदाहरणार्थं कन्या इत्यत्र अर्धमात्रा आदितः उदात्तः, अध्यर्धमात्रा इत्युक्ते 1.5 मात्रा तावत् अनुदात्ता।
अवगतं वा? अत्र यतोहि अनुदात्तस्य कालः दीर्घः वर्तते, अतः अनुदात्तः स्फुटं ज्ञायते, स्फुटं प्रतीयते। तो यहाँ पर दो मात्राएं सुनेंगी, तो मतलब दो मात्रा के काल होगा, तो उसका मतलब 0.5 उदात्त है और बाकी अनुदात्त, ऐसा क्या? 1.5 हाँ, 1.5 अनुदात्त अनुदात होगा, और ये अनुदात का काल दीर्घ है, लंबा है, तो अनुदात का श्रवण अच्छा सा होगा। कन्या ये स्वरित में भी एक अलग टाइप है क्या? मतलब 1.5 टाइम 1.5 अनुदात है। हाँ, उसका जो काल अनुदात है, के जैसे ही है, अनुदात के जैसे ही है। हाँ, कन्या, और उसका श्रवण जो है, इसके बाद अगर कोई उदात आएगा, हाँ, या अनुदात आएगा, तब इसका श्रवण अच्छे से होगा, उस अनुदात का। देखते हैं। और जैसे एक प्लुत है, मानव का, एक प्रयोग है, मानव का ये प्रयोग है। तो यहाँ जो प्लुत है उसका स्वरित हुआ है। प्लुत का मतलब 3 मात्रा का, तत्र अर्धमात्रा तावत् आदितः उदात्तः भवति, अर्धतृतीय मात्रा इत्युक्ते 2.5 किं भवति? अनुदात्ता भवति। अर्धमात्रा अनुदात्ता भवति, अर्धतृतीयमात्रा अनुदात्ता भवति, आदितः अर्धमात्रा तावत् उदात्तः भवति। अवगतं वा? अत्र मतभेदः वर्तते। हर एक स्वरित अक्षर में जो पहले अर्धमात्रा ही उदात्त रहेगा। हाँ, बाकी तो ये जो भी काशिकाकार का अभिप्राय है। काशिकाकार अत्र महान् मतभेदः वर्तते। मतभेदः अयं यत् काशिकाकारः अथवा प्राचीनाः ते किं मन्यन्ते इति चेत् अर्धमात्राकालः उदात्तः भवति, अवशिष्टः कालः अनुदात्तो भवति इति प्राचीनानाम् अभिप्रायः। काशिकाकार कौमुदीकाराणां मध्ये मतभेदः वर्तते। काशिकाकारः किं वदति? ह्रस्वग्रहणम् अतन्त्रम् अर्धमात्राकालस्य उपलक्षकम् इति वदति। परन्तु कौमुदीकारः किं वदति? ह्रस्वग्रहणम् अतन्त्रं सत्यं, परन्तु ह्रस्वदीर्घप्लुतानाम् अर्धभागस्य उपलक्षकमिदम् इति वदति। अतन्त्रम् इत्युक्ते अप्रधानं। तो ह्रस्व इस शब्द का कोई मान्यता नहीं है, केवल अर्धम इसका ग्रहण लेना चाहिए। स्वरितस्य अर्धम उदात्तो भवति, अवशिष्टम अर्धम अनुदात्तं भवति इत्यर्थः कौमुदीकारस्य मते। अवगतं वा? एवञ्च मतलब वहां पे उच्यते। हाँ, तो इसका मतलब है कि वो 0.5 और 1.5 होने के बजाय 1 हो जाएगा, या 0.5 2.5 होने के बजाय 1.5 1.5 हो जाएगा। एवं सत्यं। ह्रस्वदीर्घप्लुतानाम् अर्धमात्रा आदितः उदात्तः, अवशिष्टः अनुदात्तः इति काशिकाकाराः प्राचीनाः। नवीनाः किं वदन्ति? ह्रस्वदीर्घप्लुतानाम् आदितः अर्धभागः उदात्तः, न अर्धमात्राभागः। आधा मात्र नहीं है, तो पूरा आधा भाग उदात्त होगा, तो आधा भाग अनुदात हो जाएगा ह्रस्व और दीर्घ और प्लुत के। तो अब यहाँ इसको आप इसमें देखें तो काशिकाकारस्य मतः कथं भवति? एकमात्रा कालः ह्रस्वः, तत्र आधा अर्धर्धभागः तावत् उदात्तः अनुदात्तः इति। नीलवर्णयुक्तः उदात्तः, हरितवर्णयुक्तः अनुदात्तः इति चेत् तत्र ह्रस्वे तावत् अर्धमात्राकालः उदात्तः, अर्धमात्राकालः अनुदात्तः। दीर्घे कथं भवति काशिकाकारस्य मते? अर्धमात्रा उदात्तः, अवशिष्टः भागः अनुदात्तः इति। अध्यर्धमात्रा अनुदात्तः इति। एवं वा? 25% 75% एवं विभागः दीर्घस्य। प्लुते कथं भवति? अर्धमात्राकालः उदात्तः, अर्धतृतीयमात्रः 2.5 किं भवति? अनुदात्तः इति। एवं तावत् काशिकाकारस्य अभिप्रायः। केवलं
0.5 भवति अर्धमात्राकालः उदात्तः भवति इति काशिकाकारस्य अभिप्रायः। कौमुदीकारः कथं भवति? ह्रस्वः तावत् एवं भवति। ह्रस्वः अर्धर्धमात्रा उदात्तानुदात्तयोः। एवं दीर्घे एकमात्राकालः उदात्तः, एकमात्राकालः अनुदात्तः। क्षम्यतां, प्लुतः, प्लुते अपि एवमेव अध्यर्धमात्रा उदात्तः, अध्यर्धमात्रा अनुदात्तः इति। क्षम्यताम्, अत्र दोषः, टङ्कणे दोषः जातः। प्लुतः त्रिमात्राकालः, त्रिमात्राकाले प्लुते अपि एवमेव व्यवहारः। अवगतं वा? एवं च तत्र तस्यादित उदात्तम् अर्धह्रस्वम् इति सूत्रम् एवं वर्ण्यते। व्याख्यासूत्रमिदम्, इदं न परिभाषासूत्रं, न विधिसूत्रं, न संज्ञासूत्रं, न नियमसूत्रम्, इदं तावत् व्याख्यानसूत्रम्। स्वरितः उक्तः सः स्वरितः कीदृशः भवति इति चेत् एवम् अस्ति। तस्य आदितः उदात्तं भवति, अवशिष्टः भागः अनुदात्तो भवति। भवतु, अत्र वयं समापयामः। अस्तु, पुनः तत्र एकश्रुतिः इत्यादिकं सर्वं तत्र वर्ण्यते अग्रे। अवगतं वा? प्रष्टव्यं किमपि अस्ति वा? शङ्काः सन्ति वा? एकः शङ्का एव अस्ति, अन्ततो गत्वा कस्य मतस्य स्वीकरणं भवति? प्राचीनस्य? इत्युक्ते प्राचीनाः मन्यन्ते अर्धह्रस्वम् इति तावत् अर्धह्रस्वशब्दस्य अर्धमात्राकालः उपलक्षकम् इति तस्य तेषाम् आशयः। परन्तु नवीनाः तथा नाङ्गीकुर्वन्ति। नवीनाः ते एवं मन्यन्ते ह्रस्वशब्दस्य अप्राधान्यम् अस्ति इति चेत् तर्हि कुत्रापि अर्धभागः अथवा अर्धमात्राकालः इति कथं स्यात् व्यवहारः? यदि ह्रस्वग्रहणम् अतन्त्रम् इति उच्यते, ह्रस्वग्रहणम् अतन्त्रं प्रधानम् इति उच्यते, तर्हि अर्धशब्दस्यैव अर्थः स्वीकरणीयः खलु? यदि अर्धशब्दस्य अर्थः स्वीक्रियते तर्हि सर्वत्र अर्धभागः उदात्तः, अवशिष्ट अर्धभागः अनुदात्तः, एवमेव कर्तव्यं। कथम् अर्धमात्राकालः स्वीक्रियते, अर्धमात्राकालः इति स्वीक्रियते तर्हि ह्रस्वग्रहणम् अतन्त्रं न जातं, तन्त्रमेव जातं, प्रधानमेव जातम्। स्पष्टम्। अतः ते मतं नाङ्गीकुर्वन्ति। वस्तुतः नवीनाः साधवाः सूत्रे अस्मिन् व्याख्यानं तावत् ये ते कुर्वन्ति ते सन्ति। एवमस्ति। दोषः नवीन मत ही स्वीकार करना चाहिए। स्वीकार करना चाहिए। प्राचीन मत जो है वो इतना प्रबल नहीं है युक्तियों से। तो एवमस्ति। इत्युक्ते अर्धमात्रा अपेक्षया अर्धशब्दस्य एव प्राधान्यं वयं स्वीकुर्मः खलु? वर्णस्य अर्धभागः करणीयः, यत्र आदिमः भागः उदात्तः, अन्तिमो भागः अनुदात्तः, इत्येवं कृत्वा तत्र व्यवहारः कर्तव्यः। अस्तु, धन्यवादः।